वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम्। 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 वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम्।
वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् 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 वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम्
वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं यो रामकवचं हरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् वज्रपञ्जरनामेदं